श्री विष्णु सहस्त्रनाम श्रोत। ओम नमो भगवते वासुदेवाय नमः। ओम विश्वम विष्णु वसिष्ठकारो भूत भव्य भवत प्रभु भूतकृत भूत भ्रत भावो भूतात्मा भूत भावनः भूतात्मा परमात्मा च मुक्तानां परम गति अव्यः पुरुष साक्षी क्षेत्रज्ञो अक्षर एव च योगो योग विदाम नेता प्रधान पुरुषेश्वरः नारसिंह वपो श्रीमान केशवः पुरुषोत्तमः सर्वः शर्वः शिव स्थाणु भूतादिनिधि अव्यः संभवो भावनो भर्ता प्रभवः प्रभु ईश्वरः स्वयंभू शंभु आदित्यः पुष्कराक्षो महाश्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषिकेशः पद्मनाभो अमर प्रभु विश्वकर्मा मनुस्तुत्वा स्थविष्टः स्थवीरो ध्रुवः अग्राः शाश्वतः कृष्णो लोहिताक्षः प्रतर्दनः प्रभुतः त्रिककुबधाम पवित्रं मङ्गलं परम ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापति हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृति आत्मवान् सुरेशः शरणं शर्म विश्वं रेतः प्रजाभवः अह संवत्सरो व्यालः प्रयतः सर्वदर्शनः अजः सर्वेश्वरः सिद्ध सिद्धे सर्वादि अच्युत्यः वृषाकपि अम्मि यात्मा सर्वयोग विनिसृतः वशु वशु मना सत्यः समात्मा सम्मितः समः अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृति रुद्रो बहुशिरावर्भु विश्वयोनि शुचिश्रवा अमृतः शाश्वतः स्थाणु वरारोहो महातपा सर्वगः सर्वविद्भानु विश्वक्सेनो जनार्दनः वेदो वेदविद अव्यंगो वेदांगो वेदवित् कवि लोकाक्षः सुराक्षयो धर्माक्षः कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दृष्टः चतुर्भुजः भ्राजिष्णुभोजनं भोक्ता सहिष्णुः जगदादिजः अनघो विजयोजेता विश्वयोनि पुनर्वसुः उपेन्द्रो वामनः प्रांशु अमोघः शुचि ऊर्जितः अतीन्द्रः संग्रह सर्गो धृतात्मा नियमो यमः वेदो वैद्यः सदा योगी वीरहा माधवो मधु अति इंद्रियो महामायो महोत्साहो महाबलः महाबुद्धि महावीर्यो महाशक्ति महाधृति अनिर्देश्य वपु श्रीमान अमीयात्मा महाद्रिधृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गति अनिरुद्धः सुरानन्दो गोविन्दो गोविन्दाम्पति मरीचिः दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपाः पद्मनाभः प्रजापति अमृत्यु सर्वद्रक्षिः सन्नदाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विष्णुतात्मा सुरारिः गुरुः गुरुतमोधाम सत्यः सत्यपराक्रमः निमिषो अनिमिषः स्त्रवी वाचस्पति उदारः धी अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृतः संप्रमर्दनः संवर्तको वही अनिलो धरणीधरः सुप्रसादः प्रसन्नात्मा विश्वधृक् विश्वभुक् विभु सत्कर्मा सकृतः साधु जहनु नारायणो नरः असंख्ययो अप्रमेयात्मा विशिष्टः शिष्टकृत शुचि सिद्धार्थः सिद्धकल्प संकल्पः सिद्धिदः सिद्ध सिद्धि साधनः वृषाहि वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानस्य विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसु नैकरूपो बृहद्रूपः शिशिविष्टः प्रकाशनः ओजः तेजो धृतिधरः प्रकाश आत्मा प्रतापनः रिद्धः स्पष्ट अक्षरो मंत्रः चंद्राक्षो भास्कर धृति अमृता शुद्ध भव भानु शशबिंदु सुरेश्वरः औषधम जगत सेतु सत्य धर्म पराक्रम भूत भव्य भवतनाथः पवनः पावनो अनलः कामः कामकृतकान्तः कामः कामप्रदः प्रभु युगादि कृत युगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजित अनन्तजित इष्टो विशिष्टः शिशेष्टः शिखण्डी नहुषो वृषः क्रोधहा क्रोधकृतकर्ता विश्वबाहु महीधरः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपां निधिर्शिष्टानाम् अप्रमत्त
प्रतिष्ठितः स्कंदः स्कंदधरो धुर्यो वर्धो वायुवानः वासुदेवो बृहद्भानु आदिदेवः पुरन्दरः अशोकः तारणः तार शूरः शौरी जनेश्वरः अनुकूलः शतावर्तः पद्मनिभीक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्षिरिद्धो वृद्धात्मा महाक्षो गरुड़ध्वज अतुलः सर्भो भीमः समयज्ञो हवीर हरि सर्वलक्षण लक्षण्यो लक्ष्मीवान् समिति जयः विक्षरुरोहितो मार्गो हेतु दामोदरशः महीधरो महाभागो वेगवान् अमिताक्षणः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः कर्णं कारणं कर्ता विकर्ता गहनो गुह व्यवसायो व्यवस्थानः संस्थानः स्थानदो ध्रुवः परदि परम स्पष्टः तुष्टः पुष्ट शुभेक्षणः रामो विरामो वीरजो मार्गो नियो नयो अनयः वीरः शक्तिमतां श्रेष्ठः धैर्यो धर्म विद्युतमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः भृतु हिरण्यगर्भः शत्रुनो व्यापतो वायुर्धो छड्जः ऋतुषुदर्शनः कालः परम श्रेष्ठि परिग्रह उग्रह संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारः स्थावरः स्थाणु प्रमाणं बीजं व्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विणो स्थविष्ठो अभूर्धर्म यूपो महास्मखः नक्षत्रनेमि नक्षत्री क्षम छामः समिहनः यज्ञ इज्यो महेज्य च कृतुः सत्रम सतां गति सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुक्तं प्रसुव्रतः सुमुखः सूक्ष्मः सुघोषः सुगदः सुहृत् मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुप धर्मकृद धर्मी सद सक्षरम अक्षरम सविज्ञाता सहस्रांशो विधाता कृतलक्षणः गभस्तिनेमि शतवत्स सिंहो भूत महेश्वर आदिदेवो महादेवो देवेशु देवभृत गुरु उत्तरो गोपतीर गोपता ज्ञानगम्य पुरातनः शरीरभूत भृग भोक्ता कपीन्द्रो भूरि दक्षिणः सोमतो अमृतपः सोमः पुरीजित पुरु सत्तमः विनियोजयः सत्यसन्धो दाशार्ह सावन्तां पतिः जीवो विनयिता साक्षी मुकुंदो अमित विक्रमः अम्भो निधिर तात्मा महोदधिशयो अंतकः अजो महारः स्वभाव्यो जितामित्रः प्रमोदनः आनंदो नंदनो नंदः सत्यधर्मा त्रिविक्रमः महर्षि कपिलाचार्यः कृतज्ञो मेदिनीपति त्रिपद स्त्री दशाक्षयो महाशृंगः कृतांतकृत महावराहो गोविंदः शुणेशः कनकांदनी गुहो गंभीरो गहन गुप्तचक्र गदाधर वेदास्वांगो अजितः कृष्णो दृढः संकर्षणो अच्युतः वरुणो वरुणो वृक्षः पुष्कराक्षो महामना भगवान् महाभग हानंदी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णु गति सत्तमः सुगंधवा खंड पर सुरदारुणो द्रविणप्रदः दिवि स्पक शर्वद्रक व्यासो वाचस्पति अयोनिजः त्रिशामा सामगः साम निर्वाणं भेजजम्भीषक संन्यासकृत क्षम शांतो निष्ठा शांति परायणं शुभांगः शांतदः इष्टवा कुमुदः कुवलेशयः गोहितो गोपति गोप्ता वृषभाक्षो वृषप्रियः अनिवर्तिनी व्रतात्मा संक्षेपाण क्षेमकृत शिव श्रीवत्स वक्षा श्रीवासः श्रीपति श्रीमत्तांबरः श्रीधः श्रीशः श्रीनिवासः श्रीनिधि श्रीविभावः श्रीधर श्रीकरः श्रेयः श्रीमान लोकत्रयाश्रयः स्वक्षः श्वंगः सतानंदो नंदिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्ति इच्छणि संशयः उदर्तन सर्वत्र चतुर्निशः शात्वत स्थिर भूषयो भूषण भूर्वि शोकः शोकनाशः अच्युतमानिच कुंभो विशुद्धात्मा विशोधनः अनिरुद्धो स्प्रतिरथः प्रमुदनो अविविक्रमः कालनेमि ह्यावीरः शौरी सूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केहिषिता हरिकामदेवः कामपालः कामिकान्तकृतागमः अनिर्देश्य
पुरविष्णुः वीरो अन्तः धनञ्जयः ब्रह्माण्यो ब्रह्मकृत ब्रह्मो ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्रह्मा प्रिय महाकर्मो महाकर्मा महातेजा महारगः महाकृत माज्वा महायज्ञो महाहवि स्तवज्ञ स्त्रोप्य श्रोत स्तुति स्तुता रणप्रिय पूर्णपूर्यिता पुण्यः पुण्यकीर्तिर्रामयः मनोज वस्ति तीर्थकरो वसुरेता वशुप्रदः वशुप्रदो वसुदेवो वशुर्वशु मनाहवि सद्गति संकृति सत्ता सद्भृति सत्परायणः सूरसेनो यदुश्रेष्ठः सन्निवासः सुयामुनः भूतावाशो वासुदेवः शर्वा सुनिलयो अनलः दर्पहा दर्पदो दृप्तो दुधर्दा अथा पराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्ति अमूर्तिमान अनेकमूर्तिर्व्यक्तः शतमूर्ति सनातनः एको नैक स वह कह किं यत् तत् पद्मनुतमं लोकबंधु लोकनाथो माधवो भक्तवत्सल सुवर्णो वर्णो हेमांगो वरांगः चंदनागंदी वीरहा विषमः शून्यो घृताशिर अचल अचलः अमानी मान दोमान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेध जो धन्यः सत्यमेधा धराधर तेजो वृषो धुतिधरः सर्वशस्त्रभृतांबरः प्रगो निग्रहो व्यग्रो नैकशृंगो गदाग्रजः चतुर्मूर्ति चतुर्बाहु चतुर्व्यूह चतुर्गति चतुरात्मा चतुर्भावः चतुर्वेद विदेकपाक समावेतो अनिवृतात्मा दुर्जयो दुर्तिक्रमः दुर्लभो दुर्गमो दुर्गो दुरावासो दुराहिहा शुभांगो लोकसारंगः शुतंतु स्तनवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवः सुंदरः सुंदो रत्ननाभ सुलोचनः अकरो वाजसन श्रृंगी जयंतः सर्वविजयी सुवर्णविदुर क्षोभ्यः सर्वभागीश्वरः महाहृदो महागर्तो महाभूतो महानिधः कुमुदः कुदरः कुन्दः पर्जन्यः पावनो अनिलः अमृतांशो अमृतवपु सर्वज्ञः सर्वतोमुखः सुलभः सुव्रतः सिद्धः शत्रुजिन्न श्रुतापनः न्यग्रोधो अदुम्भरो अश्वत्थः चाणूराग्रनि सुदनः सहस्राक्षी सप्तजीवः सप्तात्मा सप्तवाहनः अमूर्तिरनघो अचिन्तयो भयकृत भयनाशः अणुबृहद् कृशस्थलो गुणभृतिकृन् महान् अधृतः शिवधृत स्वालस्य प्राणवंशो वंशवर्धनः भारकृत कथितो योगी योगीश सर्वकामदः आश्रमः श्रमणः क्षामः सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दम इता दमः अपराजिता सर्वशहो नियन्तां नियमो यमः शतवान् सात्विकः सत्य सत्य धर्मपरायण अभिप्रायः प्रियार्हो अर्ह प्रियकृत प्रीतिवर्धनः विहाय सगतिर्ज्योति सुरुचिर भुग विभु रविर विरोचन सूर्यः सविता रवि लोचनः अनंतो हुत भुक भोक्ता सुकतो नैकजो अग्रजः अनिर्विणः सदा महर्षि लोकशिष्टाम् अद्भुतः शनात सनातमः कपिलः कपिर्व्यः स्वदिष्टः स्वस्तिकृत स्वस्ति स्वस्ति भुक् स्वस्ति दक्षिणः अरद्रः कुण्डलीचक्री विक्रम्यो अर्जितः शासनः शब्दातिगः सप्तशः शिशिरः सर्वरिकरः अक्रुः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्रतमो वीतभयः पुण्यश्रवणकीर्तनः उत्तराणोद्रक् कृतिहा पुण्यो शु स्वप्ननाशः वीरः रक्षणो शन्तु जीवनः पर्यवस्थितः अनंतो रूपा अनंतश्री जितमन्युभयापः चतुर्षो गंभीरात्मा विदिशो व्यादिशोद्दिशः अनादि भूर्भुवो लक्ष्मी सुवीरो रुचि रागंधः जननो जन जन्मादि भीमो भीम पराक्रमः आधार नीलयो दाता पुष्पहासः प्रजागरः उद्गः सतपथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्यु जरातिगः भूर्भवः स्वस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञांगो यज्ञवाहनः यज्ञभृत यज्ञकृत यज्ञ यज्ञभुक् यज्ञसाधनः यज्ञान्तकृत यज्ञगुहा मन्नमनाद एव च आत्मयोनि स्वयं जातो व्याख्यानः सामगायनः देवकीनंद स्पष्टता सी क्षीशः पापनाशनः शङ्खभृगनन्दिकी
चक्री शाङ्गधर्वा गदाधरः रथाङ्गपाणिर्क्षोभयः सर्वप्रणनायुधः सर्वप्रहरनायुध ओम नमः इति। यह वीडियो आपको अच्छा लगा हो तो प्लीज़ वीडियो को लाइक करें, शेयर करें। धन्यवाद।